इत्युक्ता सीतया घोराः राक्षस्य क्रोधमूर्च्छिताः। काश्चिज्जग्मुस्तदा ख्यातुम् रावणस्य तरस्विनः ततः सीतामुपागम्य राक्षसो घोरदर्शनाः पुनः परुषमेकार्धमनर्धार्धमधाब्रुवन् अद्येदानीं तवानार्ये सीते पापविनिष्टे राक्षसो भक्षयिष्यन्तु मांसमेतद्यथा सुखम्। सीतां ताभिरनार्याभिर्दृष्ट्वा सन्तर्जितां तदा राक्षसी त्रिजटा वृद्धा शयानावाक्यमब्रवीत्। आत्मानं खादता नार्याः न सीतां भक्षयिष्यथ जनकस्य सुताम् इष्टां स्पृशां दशरथस्य च स्वप्नोश्च मया दृष्टः दारुणो रोमहर्षणः राक्षसानामभावाय भक्तिरस्याभवाय च। एवमुक्ता त्रिजटया राक्षस्य क्रोधमूर्च्छिताः सर्व एवाब्रुवन्धीताः त्रिजटां तामिदं वचः कथयस्व यया दृष्टस्वप्नः अयं कीदृशोऽनिति तासां श्रुत्वापि वचनं राक्षसीनां मुखाच्छ्रितम् उवाच वचनं काले त्रिजटा स्वप्नसंस्कृतम्। जगदन्तमयीं दिव्यां सीताम् अन्तरिक्षतां युक्तां हंससहस्रेण स्वयमास्थाय राघवः शुक्रमाल्याम्बरधरः लक्ष्मणेन सहागतः। स्वप्ने चाद्य मया दृष्टा सीता शुक्लाम्बरावृता सागरेण परिक्षिप्तम् श्वेतं पर्वतमास्थिता रामेण सङ्गता सीता भास्करेण प्रभायधा। राघवस्य मया दृष्टः चतुर्दन्तं महागजम् आरूढशैलसङ्काशम् चचार सह लक्ष्मणः। ततस्तौ नरशार्दूलौ दीप्यमानौ स्वतेजसा शुक्लमाल्याम्बरधरौ जानकीं पर्युपस्थितौ। ततस्तस्य नगस्याग्रेस्याकाशस्त्वत्रिदन्तिनः भर्त्रा परिगृहीतस्य जानकी स्कन्धमाश्रिता भर्तृलङ्कात्समुत्पत्य तदक्षमललोचना चन्द्रसूर्यो मया दृष्टा पाणिना परिमार्जति। ततस्ताभ्यां कुमाराभ्यामास्थितः स गजोत्तमः सीतया च विशालाक्ष्या लङ्काया उपरि स्थितः। वाण्डुरऋषभयुक्तेन रथेनास्त्रैजास्वयम् योपयातः सीतया सह भार्यया लक्ष्मणेन सह भ्रात्रा सीतया सह वीर्यवान् आरुह्य पुष्पकं दिव्यं विमानं सूर्यसन्निभम् उत्तरां दिशमालोक्य जगाम पुरुषोत्तमः। एवं स्वप्ने मया दृष्टो रामो विष्णुपराक्रमः लक्ष्मणेन सह भ्रात्रा सीतया सह भार्यया न हि रामो महातेजाः यथोजेतुं सुरासुरैः राक्षसैर्वा जान्यैर्वा स्वर्गपापजनैर्वा। रावणस्य मया दृष्टः क्षितौ तैलसमुक्षितः रक्तवासाः पिबन्मत्तः करवीरकृतस्त्रिजः विमानात् पुष्पकादद्य रावणः पतितो भुवि कृष्यमाणस्य दृष्टः मुण्डः कृष्णाम्बरः पुनः रथेन खरयुक्तेन रक्तमाल्यानुलेपनः इदं तैलम् असंनृत्यन् भ्रान्तचित्ताकुलेन्द्रियः गर्दभेन ययौ शीघ्रम् दक्षिणां दिशमास्थितः। पुनरेव मया दृष्टः रावणो राक्षसेश्वरः पतितावाक्षिराः भूमौ गर्दभाभयमोहितः सहसोत्थाय सम्भ्रान्तः भयार्तो मदविह्वलः उन्मत्तैव जिह्वासाः दुर्वाक्यं प्रलपन्बुः दुर्गन्धं दुस्सहं घोरं सुनिरं नरकोपमं मलपङ्कं प्रविश्यासु मग्नस्तत्र स रावणः कण्ठे बद्ध्वा दिशग्रीवं प्रमदा रक्तवासिनी कायी कर्दमलिप्ताङ्गी दिशं याम्यां प्रकर्षति। एवं तत्र मया दृष्टः कुम्भकर्णो निशाचरः रावणस्य सुताः सर्वे युष्टास्तैलसमुत्थिताः वराहेण दिशग्रीवः ईशमारेण चेन्द्रविदु उष्ट्रेण कुम्भकर्णश्च प्रयातो दक्षिणां दिशम्। एकस्तत्र मया दृष्टः एतच्छत्रो विभीषणः शुक्लमाल्याम्बरधरः शुक्लगन्धानुलेपनः शङ्खबिन्दुविनिर्घोषैः नृत्तगीतैरलङ्कृतः
आरुष्य शैलसङ्काशं मेघस्तनिजनिस्वनं चतुर्दन्तनिगजं दिव्यम् आस्ते तत्र विभीषणः चतुर्भुष्टकेस्तार्धं वैहायसमुपस्थितः समाजस्य मया दृष्टः गीतवादित्रनिस्वनः विभतां रक्तमाल्यानां रक्षसां रक्तवासुसां लङ्काचेयं पुरीरम्या समाजलसकुञ्जरा सागरे पतिता दृष्टा भग्नगोपुरतोरणा लङ्का दृष्टा मया स्वप्ने रावणेन सुरक्षिता दग्धा रामस्य दूतेन वानरेण तरस्विना पीत्वा तैलं प्रनृत्ताश्च प्रहसन्तो महास्वनाः लङ्कायां भस्मरूक्षायां प्रविष्टा राक्षसस्त्रियः कुम्भकर्णादयस्तेने सर्वे राक्षसपुङ्गवाः रक्तं निवसनं दृश्य प्रविष्टा गोमयहृदे अपगच्छ धनस्य ध्वं सीतामापसराघवः घातयेत् परमामर्षे सर्वैस्वार्थं विराक्षसैः प्रियां बहुमतां भार्यां वनवासमनोव्रतां भर्तितां तद्धितां वापि नानुमोऽस्ति राघवः सदलं क्रूरवाक्यैर्वः तान्त्वमेवाभिधीयताम् अभियाचामवैदेहीम् एतद्धुममरोचते यस्यामेवं विषस्वप्नो दुःखितायां प्रदृश्यते सा दुःखैर्वीरैर्मुक्ता प्रियं प्राप्नोत्यनुत्तमम् भर्तितामपि याचध्वं राक्षस्यस्मिन् विवक्षया राघवाद्भुजेन्द्रोरं राक्षसानामुपस्थितम् प्रणिपातप्रसन्ना हि मैथिली जनकात्मजा अलमीषा परित्रातुं राक्षस्यो महतो भयात् अपि चास्याविचात् दुःखमुपस्थितम् अदुःखार्हां मां देवीं वैधायसमुपस्थिताम् अर्धसिद्धिं तु वैदेश्याः पश्याम्यहमुपस्थिताम् राक्षसेन्द्रविनाशं च विजयं राघवस्य च निमित्तभूतमेतत् श्रोतुमस्या महत्प्रियम् दृश्यते च स्फुरच्चक्षुः पद्मपत्रनिवायतम् ईशस्य हृषितो वास्या दक्षिणायास्य दक्षिणः अकस्मादेव वैदेश्या बहुलेशः प्रकम्पते करेण हस्तप्रतिमस्तभ्यश्चोरुरनुत्तमः वेपमानस्तीचेति राघवं पुरतः स्थितम् पक्षीशाखानिलयः प्रहृष्टः पुनः पुनश्चोत्तमसान्त्ववादी सुस्वागतां वाचमुदीरयानः पुनः पुनश्चोदयतीव हृष्टः पक्षीशाखानिलयः प्रहृष्टः पुनः पुनश्चोत्तमसान्त्ववादी सुस्वागतां वाचमुदीरयानः पुनः पुनश्चोदयतीव हृष्टः इत्यार्षे श्रीमद्रामायणे आदिकाव्ये सुन्दरकाण्डे सप्तविंशः सर्गः आपदामपहर्तारं दातारं सर्वसम्पदां लोकाभिरामं श्रीरामं भूयो भूयो नमाम्यहम् येऽद्विबलो रामो लक्ष्मणस्य महाबलः राजा जेति सुग्रीवो राघवेणाभिपालितः व्यासोऽहं कोसलेन्द्रस्य रामस्याकृष्टकर्मणः हनूमान् चित्तसैन्यानां निहन्तामारुतात्मजः न रावणसहस्रं मे युद्धे प्रतिबलं भवेत् शिलाभिस्तुत्पहरतः पादपैश्च सहस्रशः अर्दयित्वा पुरीं लङ्कामभिवाद्य च मैथिलीं समुद्रार्धो गमिष्यामि शतां सर्वरक्षसाम् श्रीरामाय नमः।